छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणी विनायको भवानी शंकरो वन्दे श्रद्धा विश्वासरूपिणौ व्याख्या विना न पश्यन्ति सिद्धाः स्वान्तः स्थमेश्वरम् बोधमयं नित्यं गुरुं शंकर रूपिणम् यमाशितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते सीताराम गुणग्राम पुण्यारण्यविहारिणौ वन्दे विशुद्धविज्ञानौ कवीश्वर कपीश्वरौ उद्भवस्थिति संहारकारिणी क्लेशहारिणी सर्वश्रेयस्करी सीतां नतोऽहं रामवल्लभा जन्माया वशवर्ती विश्वम् अखिलम्
ब्रह्मादिदेवासुरा यत्सत्त्वादमृषैव भाति सकलं रज्जो यथा हेरभ्रमः यत्पादप्लवमेकमेव हि भवाम्भोधेस्ति तीर्षावताम् वन्देऽहं तमशेषकारणपरम् रामाख्यमीशं हरिम् नानापुराणनिगमागमसम्मतम् यद् रामायणे निगदितं क्वचिदन्यतोऽपि स्वान्तः सुखाय तुलसी रघुनाथ गाथा भाषा निबंध मतिमंजुल मातनु।